राधे राधे। प्रिय दर्शकों, शनिदेव का यह अत्यंत अद्भुत एवं महाशक्तिशाली कवच है। जो साधक शनि देवजन्य पीड़ा से परेशान है, महादशा, अंतरदशा, सूक्ष्म दशा, प्राण दशा, पित्यंद दशा में अगर शनि देव कष्ट दे रहे हैं या ढैया साढ़े साती के माध्यम से शनि देव कष्ट प्रदान कर रहे हैं, तो उस साधक को नित्य इस स्तोत्र के 11 पाठ करने चाहिए या श्रवण करना चाहिए, तो वह शनि देवजन्य संपूर्ण पीड़ाओं से मुक्त होता है। आइए कवच प्रारंभ करते हैं। उससे पूर्व यदि चैनल में नए हैं तो चैनल को सब्सक्राइब अवश्य कर लें। श्री शनि कवचम विनियोगः। ओम अस्य श्री शनैश्चर कवच स्तोत्र महामंत्रस्य कस्य ऋषिः अनुष्टुप् छन्दः शनैश्चरो देवता संबीजं वाम शक्तिः यं कीलकम् मम शनैश्चर कृत पीड़ा परिहारार्थे जपे विनियोगः करन्यासः। ओं सां अंगुष्ठाभ्यां नमः, सीं तर्जनीभ्यां नमः, सूं मध्यमाभ्यां नमः, सैं अनामिकाभ्यां नमः, सौं कनिष्ठिकाभ्यां नमः, सः करतलपृष्ठाभ्यां नमः। अंगन्यासः। ओं शां हृदयाय नमः, श्रीं शिरसे स्वाहा, शूं शिखायै वखट, सैं कवचाय हुं, सौं नेत्रत्याय वौखट, सहस्राय फट, भूर्भुवः स्वरोमिति दिग्बन्धः ध्यानम्। चतुर्भुजं शनिं देवं चापतूडीकृपाणकं वरदं भीमदष्ट्रं च नीलांगम्बरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोर्ध्वं मुकुटाभासं नीलगृद्धं रथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयापहं कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद् ग्रहगणोत्तमम्। अथ कवचम्। शनैश्चरः शिरो रक्षेत् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णांगो नासिकां रक्षेत् कर्णौ मे चाशिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु ऊरू मे घोररूपवान् जानुनी पातु दीर्घो मे जंघे मे मंगलप्रदः गुल्फौ गुणाकरः पातु पादौ मे पंगुपादकः सर्वाणि च ममांगानि पातु भास्करनन्दनः। फलश्रुतिः य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् अवाप्नुयात् इति। श्री शनैश्चर कवचं संपूर्णम्। श्री शनि कवचं विनियोगः। ओम अस्य श्री शनैश्चर कवच स्तोत्र महामंत्रस्य कस्य ऋषिः अनुष्टुप् छन्दः शनैश्चरो देवता संबीजं वाम शक्तिः यं कीलकम् मम शनैश्चर कृत पीड़ा परिहारार्थे जपे विनियोगः करन्यासः। ओं सां अंगुष्ठाभ्यां नमः, सीं तर्जनीभ्यां नमः, सूं मध्यमाभ्यां नमः, सैं अनामिकाभ्यां नमः, सौं कनिष्ठिकाभ्यां नमः, सः करतलपृष्ठाभ्यां नमः। अंगन्यासः। ओं शां हृदयाय नमः, श्रीं शिरसे स्वाहा, शूं शिखायै वखट, सैं कवचाय हुं, सौं नेत्रत्याय वौखट, सहस्राय फट, भूर्भुवः स्वरोमिति दिग्बन्धः ध्यानम्। चतुर्भुजं शनिं देवं
चापतूडीकृपाळकं वरदं भीमदष्ट्रं च नीलाङ्गम्बरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोर्ध्वं मुकुटाभासं नीलगृद्धं रथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयापहं कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम् अथ कवचं शनैश्चरः शिरो रक्षेत् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे चाशिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु ऊरु मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फौ गुणाकरः पातु पादौ मे पङ्गुपादकः सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः फलश्रुतिः य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् अवाप्नुयात् इति श्रीशनैश्चर कवचं सम्पूर्णम्। श्रीशनिकवचं विनियोगः। ॐ अस्य श्रीशनैश्चरकवच स्तोत्र महामन्त्रस्य कस्य ऋषिः अनुष्टुप् छन्दः शनैश्चरो देवता संबीजं वां शक्तिः यङ्कीलकम् मम शनैश्चरकृतपीडा परिहारार्थे जपे विनियोगः करन्यासः। ॐ सां अंगुष्ठाभ्यां नमः, सीं तर्जनीभ्यां नमः, सूं मध्यमाभ्यां नमः, सैं अनामिकाभ्यां नमः, शौं कनिष्ठिकाभ्यां नमः, शः करतलपृष्ठाभ्यां नमः। अङ्गन्यासः। ॐ शां हृदयाय नमः, श्रीं शिरसे स्वाहा, शूं शिखायै वखट, शैं कवचाय हुं, शौं नेत्रत्याय वौखट, शः अस्राय फट, भूर्भुवस्वरोमिति दिग्बन्धः ध्यानम्। चतुर्भुजं शनिं देवं चापतूडीकृपाळकं वरदं भीमदष्ट्रं च नीलाङ्गम्बरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोर्ध्वं मुकुटाभासं नीलगृद्धं रथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयापहं कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचं शनैश्चरः शिरो रक्षेत् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे चाशिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु ऊरु मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फौ गुणाकरः पातु पादौ मे पङ्गुपादकः सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः फलश्रुतिः य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् अवाप्नुयात् इति श्रीशनैश्चर
कवचं सम्पूर्णम्। श्रीशनिकवचं विनियोगः। ॐ अस्य श्रीशनैश्चरकवचस्तोत्रमहामन्त्रस्य कस्य ऋषिः अनुष्टुप् छन्दः। शनैश्चरो देवता संबीजं वां शक्तिः यं कीलकम्। मम शनैश्चरकृतपीडा परिहारार्थे जपे विनियोगः करन्यासः। ॐ सां अंगुष्ठाभ्यां नमः, सीं तर्जनीभ्यां नमः, सूं मध्यमाभ्यां नमः, सैं अनामिकाभ्यां नमः, सौं कनिष्ठिकाभ्यां नमः, सः करतलपृष्ठाभ्यां नमः। अङ्गन्यासः। ॐ शां हृदयाय नमः, श्रीं शिरसे स्वाहा, शूं शिखायै वखट, सैं कवचाय हुं, सौं नेत्रत्याय वौखट, सहस्राय फट, भूर्भुवस्वरोमिति दिग्बन्धः ध्यानम्। चतुर्भुजं शनिं देवं चापतूडीकृपाळकं, वरदं भीमदष्ट्रं च नीलाङ्गम्बरभूषणम्। नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं, ज्वालोर्ध्वं मुकुटाभासं नीलगृद्धं रथावहं। मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयापहं, कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं, सर्वपीडाहरं नृणां ध्यायेद् ग्रहगणोत्तमम्। अथ कवचम्। शनैश्चरः शिरो रक्षेत्, मुखं भक्तार्तिनाशनः, कर्णौ कृष्णाम्बरः पातु, नेत्रे सर्वभयङ्करः। कृष्णाङ्गो नासिकां रक्षेत्, कर्णौ मे चाशिखण्डिजः, भुजौ मे सुभुजः पातु, हस्तौ नीलोत्पलप्रभः। पातु मे हृदयं कृष्णः, कुक्षिं शुष्कोदरस्तथा, कटिं मे विकटः पातु, ऊरु मे घोररूपवान्, जानुनी पातु दीर्घो मे, जङ्घे मे मङ्गलप्रदः, गुल्फौ गुणाकरः पातु, पादौ मे पङ्गुपादकः, सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। फलश्रुतिः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां, पठति श्रद्धया युक्तः सर्वान् कामान् अवाप्नुयात् इति। श्रीशनैश्चर कवचं सम्पूर्णम्। श्रीशनिकवचं विनियोगः। ॐ अस्य श्रीशनैश्चरकवचस्तोत्रमहामन्त्रस्य कस्य ऋषिः अनुष्टुप् छन्दः। शनैश्चरो देवता संबीजं वां शक्तिः यं कीलकम्। मम शनैश्चरकृतपीडा परिहारार्थे जपे विनियोगः करन्यासः। ॐ सां अंगुष्ठाभ्यां नमः, सीं तर्जनीभ्यां नमः, सूं मध्यमाभ्यां नमः, सैं अनामिकाभ्यां नमः, सौं कनिष्ठिकाभ्यां नमः, सः करतलपृष्ठाभ्यां नमः। अङ्गन्यासः। ॐ शां हृदयाय नमः, श्रीं शिरसे स्वाहा, शूं शिखायै वखट, सैं कवचाय हुं, सौं नेत्रत्याय वौखट, सहस्राय फट, भूर्भुवस्वरोमिति दिग्बन्धः ध्यानम्। चतुर्भुजं शनिं देवं चापतूडीकृपाळकं, वरदं भीमदष्ट्रं च नीलाङ्गम्बरभूषणम्। नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं, ज्वालोर्ध्वं मुकुटाभासं नीलगृद्धं रथावहं। मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयापहं, कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं, सर्वपीडाहरं नृणां ध्यायेद् ग्रहगणोत्तमम्। अथ कवचम्। शनैश्चरः शिरो रक्षेत्,
मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे चाशिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु ऊरु मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फौ गुणाकरः पातु पादौ मे पङ्गुपादकः सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः फलश्रुतिः य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् अवाप्नुयात् इति श्रीशनैश्चर कवचं सम्पूर्णम्। श्रीशनिकवचं विनियोगः। ॐ अस्य श्रीशनैश्चरकवच स्तोत्र महामन्त्रस्य कश्यप ऋषिः अनुष्टुप् छन्दः शनैश्चरो देवता संबीजं वां शक्तिः यङ्कीलकम् मम शनैश्चरकृतपीडा परिहारार्थे जपे विनियोगः करन्यासः। ॐ सां अंगुष्ठाभ्यां नमः सीं तर्जनीभ्यां नमः सूं मध्यमाभ्यां नमः सैं अनामिकाभ्यां नमः शौं कनिष्ठिकाभ्यां नमः सः करतलपृष्ठाभ्यां नमः अङ्गन्यासः। ॐ शां हृदयाय नमः श्रीं शिरसे स्वाहा शूं शिखायै वखट सैं कवचाय हुं सौं नेत्रत्याय वौखट सहस्राय फट भूर्भुवस्वरोमिति दिग्बन्धः ध्यानम् चतुर्भुजं शनिं देवं चापतूडीकृपाळकं वरदं भीमदष्ट्रं च नीलाङ्गम्बरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोर्ध्वं मुकुटाभासं नीलगृद्धं रथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयापहं कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचम् शनैश्चरः शिरो रक्षेत् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे चाशिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु ऊरु मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फौ गुणाकरः पातु पादौ मे पङ्गुपादकः सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः फलश्रुतिः य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् अवाप्नुयात् इति श्रीशनैश्चर कवचं सम्पूर्णम्। श्रीशनिकवचं विनियोगः। ॐ अस्य श्रीशनैश्चरकवच स्तोत्र महामन्त्रस्य कश्यप ऋषिः अनुष्टुप् छन्दः शनैश्चरो देवता संबीजं वां शक्तिः यङ्कीलकम् मम शनैश्चरकृतपीडा परिहारार्थे जपे विनियोगः करन्यासः। ॐ सां अंगुष्ठाभ्यां नमः सीं तर्जनीभ्यां नमः सूं मध्यमाभ्यां नमः सैं अनामिकाभ्यां नमः शौं कनिष्ठिकाभ्यां नमः सः करतलपृष्ठाभ्यां नमः
अंगन्यासः। ॐ शां हृदयाय नमः। श्रीं शिरसे स्वाहा। शूं शिखायै वखट। शैं कवचाय हुं। शौं नेत्रत्याय वौखट। सहस्राय फट। भूर्भुवस्वरोमिति दिग्बन्धः ध्यानम्। चतुर्भुजं शनिं देवं चापतूडीकृपाळकं वरदं भीमदष्ट्रं च नीलाङ्गम्बरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोर्ध्वं मुकुटाभासं नीलगृद्धं रथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयापहं कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचम्। शनैश्चरः शिरो रक्षेत् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे चाशिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु ऊरु मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फौ गुणाकरः पातु पादौ मे पङ्गुपादकः सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। फलश्रुतिः य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् अवाप्नुयात् इति श्रीशनैश्चर कवचं सम्पूर्णम्। श्रीशनिकवचं विनियोगः। ॐ अस्य श्रीशनैश्चरकवच स्तोत्र महामन्त्रस्य कस्य ऋषिः अनुष्टुप् छन्दः शनैश्चरो देवता संबीजं वां शक्तिः यं कीलकम् मम शनैश्चरकृतपीडा परिहारार्थे जपे विनियोगः। करन्यासः। ॐ सां अंगुष्ठाभ्यां नमः सीं तर्जनीभ्यां नमः सूं मध्यमाभ्यां नमः सैं अनामिकाभ्यां नमः शौं कनिष्ठिकाभ्यां नमः सः करतलपृष्ठाभ्यां नमः। अंगन्यासः। ॐ शां हृदयाय नमः। श्रीं शिरसे स्वाहा। शूं शिखायै वखट। शैं कवचाय हुं। शौं नेत्रत्याय वौखट। सहस्राय फट। भूर्भुवस्वरोमिति दिग्बन्धः ध्यानम्। चतुर्भुजं शनिं देवं चापतूडीकृपाळकं वरदं भीमदष्ट्रं च नीलाङ्गम्बरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोर्ध्वं मुकुटाभासं नीलगृद्धं रथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयापहं कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचम्। शनैश्चरः शिरो रक्षेत् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे चाशिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु ऊरु मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फौ गुणाकरः पातु पादौ मे पङ्गुपादकः
सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। फलश्रुतिः य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् अवाप्नुयात् इति श्रीशनैश्चर कवचं सम्पूर्णम्। श्रीशनिकवचं विनियोगः। ॐ अस्य श्रीशनैश्चर कवच स्तोत्र महामन्त्रस्य कस्य ऋषिः अनुष्टुप् छन्दः। शनैश्चरो देवता संबीजं वां शक्तिः यं कीलकम्। मम शनैश्चर कृतपीडा परिहारार्थे जपे विनियोगः। करन्यासः। ॐ सां अंगुष्ठाभ्यां नमः, सीं तर्जनीभ्यां नमः, सूं मध्यमाभ्यां नमः, सैं अनामिकाभ्यां नमः, सौं कनिष्ठिकाभ्यां नमः, सः करतलपृष्ठाभ्यां नमः। अङ्गन्यासः। ॐ शां हृदयाय नमः, श्रीं शिरसे स्वाहा, शूं शिखायै वखट, सैं कवचाय हुं, सौं नेत्रत्याय वौखट, सहस्राय फट, भूर्भुवस्वरोमिति दिग्बन्धः ध्यानम्। चतुर्भुजं शनिं देवं चापतूडीकृपाणकं वरदं भीमदष्ट्रं च नीलाङ्गम्बरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोर्ध्वं मुकुटाभासं नीलगृद्धं रथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयापहं कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचम्। शनैश्चरः शिरो रक्षेत् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे चाशिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु ऊरु मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फौ गुणाकरः पातु पादौ मे पङ्गुपादकः सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। फलश्रुतिः य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् अवाप्नुयात् इति श्रीशनैश्चर कवचं सम्पूर्णम्। श्रीशनिकवचं विनियोगः। ॐ अस्य श्रीशनैश्चर कवच स्तोत्र महामन्त्रस्य कस्य ऋषिः अनुष्टुप् छन्दः। शनैश्चरो देवता संबीजं वां शक्तिः यं कीलकम्। मम शनैश्चर कृतपीडा परिहारार्थे जपे विनियोगः। करन्यासः। ॐ सां अंगुष्ठाभ्यां नमः, सीं तर्जनीभ्यां नमः, सूं मध्यमाभ्यां नमः, सैं अनामिकाभ्यां नमः, सौं कनिष्ठिकाभ्यां नमः, सः करतलपृष्ठाभ्यां नमः। अङ्गन्यासः। ॐ शां हृदयाय नमः, श्रीं शिरसे स्वाहा, शूं शिखायै वखट, सैं कवचाय हुं, सौं नेत्रत्याय वौखट, सहस्राय फट, भूर्भुवस्वरोमिति दिग्बन्धः ध्यानम्। चतुर्भुजं शनिं देवं चापतूडीकृपाणकं वरदं भीमदष्ट्रं च नीलाङ्गम्बरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोर्ध्वं मुकुटाभासं नीलगृद्धं रथावहं
मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयापहं कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचम् शनैश्चरः शिरो रक्षेत् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे चाशिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु ऊरु मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फौ गुणाकरः पातु पादौ मे पङ्गुपादकः सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। फलश्रुतिः य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् अवाप्नुयात् इति श्रीशनैश्चर कवचं सम्पूर्णम्। श्रीशनिकवचं विनियोगः। ॐ अस्य श्रीशनैश्चर कवच स्तोत्र महामन्त्रस्य कस्य ऋषिः अनुष्टुप् छन्दः शनैश्चरो देवता संबीजं वां शक्तिः यं कीलकम् मम शनैश्चर कृतपीडा परिहारार्थे जपे विनियोगः। करन्यासः ॐ सां अंगुष्ठाभ्यां नमः सीं तर्जनीभ्यां नमः सूं मध्यमाभ्यां नमः सैं अनामिकाभ्यां नमः सौं कनिष्ठिकाभ्यां नमः सहा करतलपृष्ठाभ्यां नमः। अङ्गन्यासः ॐ शां हृदयाय नमः श्रीं शिरसे स्वाहा शूं शिखायै वखट सैं कवचाय हुं सौं नेत्रत्याय वौखट सहस्राय फट भूर्भुवस्वरोमिति दिग्बन्धः ध्यानम्। चतुर्भुजं शनिं देवं चापतूडीकृपाळकं वरदं भीमदष्ट्रं च नीलाङ्गम्बरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोर्ध्वं मुकुटाभासं नीलगृद्धं रथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयापहं कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचम् शनैश्चरः शिरो रक्षेत् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे चाशिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु ऊरु मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फौ गुणाकरः पातु पादौ मे पङ्गुपादकः सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। फलश्रुतिः य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् अवाप्नुयात् इति श्रीशनैश्चर कवचं संपूर्णम्। जो साधक शनिजन्य पीड़ा से परेशान है अर्थात ढैया से, साढ़े साती से या महादशा से, दशा से, अंतरदशा, पित्यंतर दशा, सूक्ष्म दशा और जो भी शनिजन्य कष्ट हैं उन कष्टों से यदि पीड़ित है तो उस साधक को इस स्तोत्र का नित्य पाठ करना चाहिए श्रद्धा पूर्वक।
या श्रवण करना चाहिए। अतः पूरा वीडियो देखने के लिए धन्यवाद। यदि चैनल में नए हैं तो चैनल को सब्सक्राइब अवश्य कर लें, साथ ही बेल आइकन प्रेस करें एवं कमेंट बॉक्स में अपनी राय अवश्य दें। मिलते हैं अगली वीडियो में, तब तक के लिए जय श्री कृष्ण, जय श्री राधे।